नमस्ते। अद्यतनपञ्चाङ्गं विश्वावसुसंवत्सरः दक्षिणायनं शरदृतुः तुलामासः शुक्लपक्षः तृतीया तिथिः अनुराधः नक्षत्रं शुक्रवासरः सूक्तिः श्वः कार्यम् अद्य कुर्वीत Tomorrow's work should be done today. अद्यतनकथा कुम्भक्षेत्रे एकः ग्रामः तत्र बहुजनाः निवसन्ति स्म तत्र एकः ज्ञानी महाज्ञानी आगतः सः महाज्ञानी इति जानन्तः जनाः तं विश्वगुरुं मन्यते स्म तस्य महाज्ञानिनः आशीर्वचांसि प्राप्तुं जनाः गताः जनाः तं ज्ञानिनं पृष्टवन्तः वयं भवतः आशीयं प्राप्तुम् आगताः तथा वयं गुरून् प्रत्यपि ज्ञातुम् इच्छामः तेन वयमपि धन्याः भविष्यामः इति सः ज्ञानी उवाच मम अनेके गुरवः सन्ति तेषु केषाञ्चन त्रयाणां स्मृतिरिष्यते मया तद् अहं वदामि इति तथा आरब्धवान् एकदा मरुद्देशे गच्छति मयि तत्र श्रान्तता सञ्जाता विरलगृहे देशे तत्र एकमेव गृहं दृष्टं तत् गृहं गत्वा जनसहायम् अयाचे तत्र एकः अर्चकः वसितवान् सः प्रतिदिनं प्रातः मन्दिरे पूजार्थं निर्गच्छति स्म यद्यपि कमपि न आगच्छति तथापि सः पुनः पुनः देवाय पूजार्थं निर्गच्छति रात्रौ आगच्छति स्म तेन सह कानिचन दिनानि अहं स्थितवान् तन्निवासे अहं ज्ञातवान् यत् अस्माकं लक्ष्यप्राप्त्यर्थं दृढतया यत्नः करणीयः अतः सः अर्चकः मम गुरुः अन्यत्र कश्चन शुनकः पिपासितः आसीत् सः नदीं गतवान् जलं पातुं नदीं दृष्टवान् तत्र जले स्वस्य शुनकस्य बिम्बं दृष्टवान् भीत्या प्रत्यागतवान् तथा पुनः पुनः गच्छति स्वबिम्बं जले दृष्ट्वा भीत्या प्रत्यागच्छति स्म एकदा अतीव पिपासितः सः कथञ्चित् धैर्येण जले कूर्दितवान् तदा तदानीं भयङ्कर स्वबिम्बरूपा समस्यापि निर्गता तेन अहं ज्ञातवान् यत् यावत्पर्यन्तम् अस्माकं भीतिः तावत्पर्यन्तं समस्याः भवन्ति समस्याः भीतिस्वरूपाः यदा धैर्येण अग्रे चरामः समस्याः नैव भवन्ति अतः सः शुनकः अपि मम गुरुः तथा अन्यत्र एकः लघुबालकः दीपस्य पुरतः तिष्ठन् आसीत् तम् अहं विनोदार्थं पृष्टवान् हे बाल त्वं जानासि कुतः दीपस्य प्रकाशः आयाति तदा सः बालः तं दीपं निर्वाप्य पृष्टवान् किं भवान् वक्तुं शक्नोति कुत्र दीपस्य प्रकाशः गतः इति इदानीं मम अहङ्कारः नष्टः अहं मूढः इति अवगतवान् अतः सः बालः अपि मम गुरुः एव अतः मम गुरवः अनेके सन्ति अस्मिन् विश्वे अहं विश्वस्य गुरुः न विश्वम् एव मम गुरुः अतः अहं विश्वगुरुः एवं ज्ञानी उवाच कथा अवगता वा प्रश्नाः कुम्भक्षेत्रे कः आगतः कुम्भक्षेत्रे कः आगतः जनाः तं ज्ञानिनं कं पृष्टवन्तः जनाः तं
ज्ञानिनं किं पृष्टवन्तः? ज्ञानिनः प्रथमः गुरुः कः? ज्ञानिनः प्रथमः गुरुः कः? ज्ञानिनः द्वितीयः गुरुः कः? ज्ञानिनः द्वितीयः गुरुः कः? ज्ञानिनः तृतीयः गुरुः कः? ज्ञानिनः तृतीयः गुरुः कः? अन्ते ज्ञानी किम् उक्तवान्? अन्ते ज्ञानी किम् उक्तवान्? धन्यवादः।